अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं तस्मै श्रीगुरवे नमः। पर्यावरणशिक्षायाः अनुभवात्मकम् अध्ययनं कर्तुं वयं विश्वविद्यालयस्य आम्रवाटिकां गतवन्तः। तत्र वृक्षमूले स्थितस्य मम अनुभवः एवं वर्तते। वृक्षाः कथं स्वावलम्बिनः भवन्ति इत्युक्ते परोपकारार्थं फलं यच्छन्ति। गलितानि फलानि वृक्षमूले पतन्ति चेदपि वृक्षस्य उन्नतये वर्धने च साहाय्यमाचरन्ति। वृक्षाः तदपेक्षितान् पदार्थान् नाम आहारं जलम् इत्यादि स्वयमेव उत्पादयन्ति। मूलानां साहाय्येन जलं स्वयं रक्षन्ति। वृक्षात् गलितपत्राणि पतन्ति, एतान्यपि वृक्षं पोषयन्ति। एवमेव वृक्षं परितः मृदः फलवत्ततां च वर्धयन्ति। अनेन एतदपि वयं ज्ञातुं शक्नुमः यत् जगति यद्यदुत्पन्नं तत्सर्वम् एकदा नश्यत्येव। वृक्षाः ये आर्ताः भवन्ति तेषां कृते आश्रयं दत्त्वा तेषां सत्कारं कुर्वन्ति। किन्तु मानवः प्रकृतौ वृक्षाणां मूले विद्यमानान् पत्रान् स्वोपयोगाय नयति। कृते च प्रतिकर्तव्यम् एष धर्मः सनातनः इत्युक्तदिशा किमपि वृक्षाणां कृते प्रत्यर्पयति चेत् तत् प्लास्टिक् अपकराः एव। एवमेव फलान् प्राप्तुं वृक्षमारोहति चेत् वृक्षाणां शाखाः कर्तयति, पत्रान् त्रोटयति। एवं सर्वत्र प्रकृतेः नाशमेव जनयति। प्रकृतौ उपविष्टस्य मम अनुभवं प्राप्य एवं चिन्तनम् आगतं। प्रकृतेः यत् सौन्दर्यं वर्तते तस्य हान्युत्पादकेषु महत् किम् इत्युक्ते तत् प्लास्टिक् एव इति सर्वेपि जानन्त्येव। किन्तु तेन विना जीवनं दुष्करम् इति स्थितिः मानवेषु दृश्यते। प्रकृतौ सर्वत्र प्लास्टिक् एव राजते इत्यतः अस्माभिः सर्वैरपि एतस्य उपयोगः न्यूनीकर्तव्यः। तथैव उपयुक्तानि 3R इति सूत्रमाध्यमेन रेड्यूस्, रीसैकल्, रीयूस् कृत्वा प्रकृतेः संरक्षणम् अवश्यं कर्तव्यम्। प्रकृतिविनाशकवस्तून् यावत् शक्यं न्यूनतया उपयोगं करोमि। प्रतिवर्षं न्यूनातिन्यूनं सस्यमेकम् आरोपयामि, पोषयामि च। प्रकृतेः संरक्षणे जागरोत्पादनं, प्रकृतौ प्लास्टिक् क्षेपणस्य न्यूनीकरणे जागृत्युत्पादनम्, अवकरान् अवकरकण्डोले एव स्थापनम्। प्रयोगात्मक अध्ययनस्य किं फलम् इति सन्देहे सति वयम् एवं वक्तुं शक्नुमः। यदा छात्रः पठति तदानीं तस्य मनसि 10% यावत् सः विषयः स्थातुं शक्नोति। एवमेव तदेव विषयं सः यदा पठनेन सः शृणोति तदानीं तत् 20% यावत् तस्य मनसि स्थातुं शक्नोति। तमेव विषयं सः यदा चित्रमाध्यमेन वा पश्यति तदानीं सः विषयः 30% यावत् तस्य मनसि दृढतया स्थातुं शक्नोति। तदेव सः किमपि चलनचित्रमाध्यमेन लघुचित्रमाध्यमेन यदा पश्यति तदानीं 50% यावत् तस्य मनसि स्थातुं शक्नोति। तमेव विषयं यदा सः चर्चामाध्यमेन वा प्रस्तुतीकरणं करोति तदानीं 70% यावत् सः विषयः तस्य मनसि स्थातुं शक्नोति। एवमेव तमेव विषयं सः प्रस्तुतिनिमित्तं पुनः पुनः अभ्यासं करोति तदानीं 90% यावत् तस्य मनसि सः विषयः स्थातुं शक्नोति। प्रयोगात्मक अध्ययनं कथं कार्यं करोति इति पश्यामः चेत् learning by doing is a method of learning that involves actively participating in a task and gaining knowledge and skills through experience. It's often more effective than reading or
लिसनिङ्ग्। यदा छात्रः प्रयोगमाध्यमेन विषयम् अवगच्छति तदा तत् श्रुतविषयेभ्यः तथा पठितविषयेभ्यः अपि दृढं मस्तिष्के तिष्ठति। हौ इट्स् वर्क्स् इन्वाल्व्स् हैण्ड्स् आन् एक्टिविटी। कार्यकरणे हस्ताः रताः भवन्ति, नाम छात्रः कार्यं स्वयमेव कृत्वा अधिगन्तुं शक्नोति इति। प्रयोरिटैस् प्राक्टिस् ओवर् थियोरि। सिद्धान्तानामपेक्षया सर्वेपि प्रयोगम् अधिकं वाञ्छन्ति। आल्वेस् फार् इम्मीडियेट् फीड्बैक्। शीघ्रप्रतिपुष्टिप्रदः भवति। हेल्प्स् डेवलप्स् बेसिक् स्किल्स् लैक् डिसिशन् मेकिङ्ग्, टीम्वर्क् एण्ड् प्राब्लम् साल्विङ्ग्। निर्णयस्वीकारः, गणकार्यं, समस्यानां समाधानम् इत्यादि सामान्यकौशलानाम् अभिवृद्धये साहाय्यं करोति। बेनिफिट्स् इति पश्यामः चेत् हेल्प्स् पीपल् कनेक्ट् वाट् दे लर्न् वित् वाट् दे एक्स्पीरियन्स्। तेषाम् अनुभवेन सह अध्येतुं सहकरोति। हेल्प्स् पीपल् अब्सर्व् एण्ड् रीट्रैन् इन्फार्मेशन्। विषयस्य साराणां सङ्ग्रहणे सहकरोति। एक्साम्पल्स् एतस्य उदाहरणानि लर्निङ्ग् टु रैड् ए बैक्, यानचालनस्य अभ्यासः। यानं वयं सैद्धान्तिकमेव अध्ययनं कुर्मः, यानचालनस्य सैद्धान्तिकम् अध्ययनं कुर्मः चेत् वयं यानं चालयितुं न शक्नुमः। एवमेव लर्निङ्ग् टु आर्गनैस् एण्ड् होस्ट् इवेण्ट्स्। सभायाः आयोजनस्य, सभा सञ्चालनस्य च अभ्यासः। लर्निङ्ग् अबौट् ए सब्जेक्ट् बै इन्वेस्टिगेटिङ्ग् एण्ड् रैटिङ्ग् ए रिपोर्ट्। कार्यक्रमाणां विचारणस्य, प्रतिवेदनलेखनस्य च अभ्यासः। एते सर्वेपि विषयाः प्रयोगं कृत्वा एव अध्येतव्याः विषयाः वर्तन्ते। प्रायोगिक अध्ययनस्य विषये वैदेशिकविद्वांसाः एवं कथयन्ति। द बेस्ट् वे आफ् लर्निङ्ग् अबौट् एनीथिङ्ग् ఈజ్ बै डूयिङ्ग्। कस्यापि वा विषयस्य भवतु उत्तम अभ्यासः इत्युक्ते तत् कृत्वा एव अध्ययनम् इति रिचर्ड् ब्रान्सन् महोदयः कथयति। I am always doing that which I cannot do in order that I may learn how to do it. यत् कार्यम् अहं सहजतया कर्तुं न शक्नोमि तत् कार्यम् अहं कथं कर्तव्यम् इति सर्वदा चिन्तयामि इति पैब्लो पिकासो महोदयः वदति। Tell me and I will forget. Teach me and I will remember. Involve me and I will learn. मां कार्यं किमपि वा मह्यं वदन्तु तत् अहं विस्मरामि। किमपि वा मह्यं पाठयन्तु अहं तत् स्मर्तुं शक्नोमि। यदि मां कार्ये नियोजयन्ति तदानीमेव अहम् अध्येतुं शक्नोमि इति बेन् फ्राङ्क्लिन् महोदयः वदति। नाट् लर्निङ्ग् बै डूयिङ्ग् बट् लर्निङ्ग् बै रिस्किङ्ग् इति टोबाबेटा महोदयः वदति। कार्यं कृत्वा अध्ययनमेव न, कार्यं साहसेन कर्तव्यम् इति अस्य अभिप्रायः वर्तते।